ॐ अस्य श्रीरामरक्षास्तोत्रमन्त्रस्य बुधकौशिकऋषिः श्रीसीतारामचन्द्रो देवता अनुष्टुप्छन्दः सीताशक्तिः श्रीमद् श्रीरामचन्द्रप्रीत्यर्थे रामरक्षास्तोत्रमन्त्रजपे विनियोगः अथ ध्यानं ध्यायेदाजानुबाहं धृतशरधनुषं बद्धपद्मासनस्थं पीतं वासो वसानं नवकमलदलस्पर्धिनेत्रं प्रसन्नम् वामाङ्कारुहसिता मुखकमलमलल्लोचनं निरलाभं नानालङ्कारदीप्तं दधतमुरजटा रामचन्द्रम् इति ध्यानं चरितं रघुनाथस्य शतकोटिप्रविस्तरम् एकैकमक्षरं एक पुंसां महापादकनाशनं ध्यात्वा नीलोत्पलश्यामं रामं राजीवलोचनं जानकीलक्ष्मणोपेतं जटामुकुटमण्डितम् सासितूणधनर्बाण पाणिनक्तञ्चरान्तकम् स्वलीलया जगत्रातु माविरभूतमजं विभुं रामरक्षां पठेत्प्राज्ञः पापघ्नीं सर्वकामदां श्रोमे राघवः पातु भालन् दशरथात्मजः कौसल्येयोदृशो पातु विश्वामित्रः प्रियः श्रुति घ्राणं पातु मुखत्राता मुखं सौमित्रिवत्सलः जिह्वां विद्यानिधिः पातु कण्ठं भरतवन्दितः स्कन्धौ दिव्यायुधः पातु भुजौ भग्नेशकार्मुखः करो सीतापतिः पातु हृदयञ्जामदग्नजित् मध्यम् पातु हरध्वंसी नाभिञ्जामवदाश्रयः सुग्रीवेषकटी पातु सक्तिनीहनुमत्प्रभुः ऊरोरगुत्तमः पातु रक्षः कलविनाशकृत् जानुनीसेतुकृत्पातु जङ्घे दशमुखान्तकः पादो विभीषणः श्रीदः पातु रामोऽखिलं वपुः एताम् रामबलोपेताम् रक्षायः सुकृते पठेत् सचिरायः सुखी पुत्री विजयी विनयी भवेत् पातालभूतलव्योमचारणच्छद्मचारिणः न द्रष्टुमपिशक्तास्ते रक्षितम् रामनामभिः रामे च रामभद्रेति रामचन्द्रेति वा स्मरन् नरो निलिप्यते पापैर्भुक्तिम् मुक्तिम् च विन्दति जगज्जैत्रैकमन्त्रेण रामनाम्नाभिरक्षितम् यः कण्ठे तस्य करस्था सर्वसिद्धयः वज्रवञ्जरनामेदैयो रामकवचं स्मरेत् अव्याहताज्ञः सर्वत्र लभते जयमङ्गलम् आदिष्टवानिथा यथा स्वप्ने रामरक्षामि मां हरः तथा लिखितवान् प्रातः प्रबुद्धो बुधकौशिकः आरामः कल्पवृक्षाणां विरामः सकलापदाम् अभिरामस्त्रिलोकानाम् रामः श्रीमान्सनप्रभुः तरुणौ रूपसम्पन्नौ सुकुमारौ महाबलौ पुण्डरीकविशालाक्षौ चिरकृष्णार्जराम्बरौ फलमूलाश्विनौ दान्तौ तापसौ ब्रह्मचारुणौ पुत्रौ दशरथस्यैतो भ्रातरौ रामलक्ष्मणौ शरण्यौ सर्वसत्त्वानां श्रेष्ठौ सर्वधनुष्मदाम् रक्षः कुलनिहन्तारौ त्रायेतान्नौ रघूत्तमौ आत्तसज्जधनुषा विशुस्पृशा वक्षया शुगिनसङ्गसङ्गिनो रक्षणाय मम रामलक्षणा अगरतः पति सदेव गच्छता सन्नद्धः कवची खड्गी चापबाणधरु युवा गच्छन्मनोरथोऽस्माकं रामः पातु सलक्ष्मणः रामोदाशरथिशूरो लक्ष्मणानुचरो बलि काकुत्स्थः पुरुषः पूर्णः कौसल्ययो रघूत्तमः वेदान्तवेद्यो यज्ञेशः पुराणपुरुषोत्तमः जानकीवल्लभः श्रीमान् अप्रमेयपराक्रमः इत्येतानि जपे नित्यम् मद्भक्तः श्रद्धयान्वितः अश्वमेधादिकम् पुण्यम् सम्प्राप्नोति न संशयः रामम् दूर्वादलः श्यामम् पद्माक्षम् पीतवाससं स्तुवन्त्यनामभिर्दिव्यैर्नते संसारिणो नरः रामम् लक्ष्मणपूर्वजम् रघुवरम् सीतापतिम् सुन्दरम् काकुत्स्थम् करुणार्णवम् गुणनिधिं विप्रप्रियं धार्मिकम् राजेन्द्रं सत्यसन्धं दशरथतनयम् श्यामलम् शान्तमूर्तिम् वन्दे लोकाभिरामं रघुकुलतिलकम् राघवम् रावणारिम् रामाय रामभद्राय रामचन्द्राय वेधसे रघुनाथाय नाथाय सीतायाः पतये नमः श्रीराम राम रघुनन्दनराम राम श्रीराम राम भरताग्रज राम श्रीराम रामरणकर्कश राम राम श्रीराम शरणं भव राम राम श्रीरामचन्द्रचरणो श्री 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 मनसा स्मरामि श्रीरामचन्द्रचरणो वरसा गृह्णामि श्रीरामचन्द्रचरणो शिरसा नमामि श्रीरामचन्द्रचरणो शरणं श्री प्रबद्धे माता रामो मत्पिता रामचन्द्रः स्वामी रामो मत्सका रामचन्द्रः सर्वस्वं मे रामचन्द्रो दयालुर्नान्यञ्जाने नैव जाने न जाने दक्षिणे लक्ष्मणो यस्य वामे तु जनकात्मजा पुरतो मार्तर्यस्य तं वन्दे रघुनन्दनं लोकाभिरामं रणरङ्गधीरं राजीवनेत्रं रघुवंशनाथम् तारुण्यरूपं करुणाकरन्तं श्रीरामचन्द्रं शरणं प्रबद्धे मनोज्वं मा ऋतुल्यवेगं जितेन्द्रियं बुद्धिमतां वरिष्ठं वातात्मजं वा नरयूथमुख्यं श्रीरामदूतं शरणं प्रबधे कूजन्तं राम, राम रामेति मधुरं मधुराक्षरम् आरुह्यः कविताशाखा वन्दे वाल्मीकिकोकिलम् आपदामपहर्तारं दातारं सर्वसम्पदां लोकाभिरामं श्रीरामं भूयो भूयो नमाम्यहम् भर्जनं भवबीजानाम् अर्जनं सुखसम्पदां तर्जनं यमदूतानां राम रामेतगर्जनं रामो सदा विजयते रामं रमेशं भजे रामेणाभिहता निशाचरचमो रामाय तस्मै नमः रामान्नास्ति परायणं परतरं रामस्य दासोऽस्म्यहं रामे चित्तलि सदा भवतु मे भो राम मामुद्धर राम रामेति रामेति रमे रामे मनोरमे सहस्रनामदुत्तुल्यं रामनामवरानने राम रामेति रामेति रमे रामे मनोरमे सहस्रनामदुत्तुल्यं रामनामवरानने राम रामेति रामेति रमे रामे मनोरमे सहस्रनामदत्तुल्यं रामनामवरानने श्रीबुधकौशिकविरचितं श्रीरामरक्षास्तोत्रं श्रीरामचन्द्रार्पणमस्तु